बोल विश्वक्सेन भगवान् की मनया यावच्छक्ति ध्यानावाहनादि षोडशोपचारं मुदया विश्वक्सेन देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु यज्ञेन यज्ञमयदन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनागं महिमानस्सदन्ते यत्र पूर्वे साध्यासन्ति देवाः विश्वक्सेनं यथास्थानं प्रवेशयामि क्षेमाय पुनरागमनाय च तदङ्गत्वेन वासुदेव सुदर्शन पुण्याः वाचनं करिष्ये ఇది సంకల్ప్య నమస్కారం చేసుకోండి చెప్పండి సుదర్శన మహాజ్వాల కోటి సూర్య సమప్రభ అజ్ఞాన అంధస్య మే దేవా విష్ణోః మార్గం ప్రదర్శయ సుదర్శన భగవానికి अभिमुखी ओमला पुष्पादिक्राय स्वादयामा दिक्राय स्वादिक्राय स्वादिक्राय स्वाहा सुखाय दिक्राय स्वाहा गौदान वाला नेत्राम महादिक्राय स्वाहा अस्त्राय वर्षसर्वारब्धे दर्शनाय नमः अनंत सपरिवाराय श्रीमते दर्शनाय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि आद्यं समर्पयामि आद्यं समर्पयामि आसनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमादि